उभयातानां सुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छितं विधातुं कृतम् अधिः अभि कृतमधिरभि ताः जगाद वामम् इव। उभयातानां सुदृशां कुसुमायुधबाणपादविवशानाम् अभिवाञ्छितं विधातुं कृतमधिरभिता जगाद वाममिव। गगनगतं मुनिनिवहं श्रावयितुं जगिद कुलवधूधर्मं धर्म्यं गलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। गगनगतं मुनिनिवहं श्रावयितुं जगिद कुलवधूधर्मं धर्म्यं गलु ते वचनं कर्म तु नो निर्मलस्य विश्वास्यम्। आकर्ण्य ते प्रतीपां वाणीं येणीदृशः वाणीमेणीदृशः परं दीनाः मा करुणासिन्धो परित्यज इति अतिचिरं परित्यजेत्यतिचिरं विलेभुः ताः विलेभुस्था। आकर्ण्यते प्रतीपां वाणीमेणीदृशपरं दीना मा करुणासिन्धो परित्यजेत्यतिचिरं विलेभुस्था। तासां रुदितैः लभितैः रुदितैर्लभितैः करुणाकुलमानसः करुण आकुलमानसः करुणाकुलमानसः मुरारे त्वं ताभिः समं प्रवृत्तः यमुनापुलिनेषु काममभिरन्तुं तासां रुदितैर्लभितैः करुणाकुलमानसो मुरारे त्वं ताभिः समं प्रवृत्तो यमुनापुलिनेषु काममभिरन्तुम्। चन्द्रकर स्यन्दलसद् सुन्दर यमुनातड अन्त वीदीषु गोपीजनोत्तरीयैः गोपीजन उत्तरीयैः आपादितसंस्तरो निषीदः त्वं निषीदस्त्वम्। चन्द्रकरस्यन्दलसत् सुन्दर यमुनातडान्तवीदीषु गोपीजनोत्तरीयैरापादितसंस्तरो न्यषीदस्तुम्। सुमधुर नर्म आलपनैः सुमधुर नर्म आलपनैः करसंग्रहणैः च चुम्बन उल्लासैः सुमधुर नर्म आलपनैः करसंग्रहणैः च चुम्बन उल्लासैः
गाढ आलिङ्गनसङ्गैः गाढालिङ्गनसङ्गैः त्वम् अङ्गना लोकम् आगुलीजकृशे त्वमङ्गनालोकमागुलीजकृशे सुमधुरनर्मालभनै करसङ्ग्रहणैश्च चुम्बनोल्लासै गाढालिङ्गनसङ्गै त्वमङ्गनालोकमागुलीजकृशे वासोहरणदिने यद् वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवश स्वान्तानां कान्द सुभ्रुवाम् अदधाः सुभ्रुवामदधा वासोहरणदिने यत् वासोहरणं प्रतिश्रुतं तासां तदपि विभो रसविवश स्वान्तानां कान्दसुभ्रुवामदधा कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपादोजं नन्दसुत त्वां त्रिजगद् सुन्दरम् उपगुह्य नन्दिताः बालाः कन्दलितघर्मलेशं कुन्दमृदुस्मेरवक्त्रपादोजं नन्दसुत त्वां त्रिजगत् सुन्दरमुपगुह्य नन्दिता बाला विरहेषु अङ्गारमयः विरहेष्वङ्गारमय शृङ्गारमयः च शृङ्गारमयश्च सङ्गमे हि त्वं नितराम् अङ्क अरमयः नितरामङ्कारमयः तत्र पुनः सङ्गमे अपि चित्रम् इदं पुनः सङ्गमेऽपि चित्रम् इदं विरहेष्वङ्कारमय शृङ्गारमयश्च सङ्गमे हि त्वं नितरामङ्कारमयस्तत्र पुनः सङ्गमेऽपि चित्रमिदम् राधातुङ्गपयोदर साधु परीरम्भ लोलुपात्मानम् आराधये भवन्तं पवनपुराधीश पवनपुर आधीश शमय सकलगदान् राधातुङ्गपयोदर साधुपरीरम्भलोलुपात्मानम् आराधये भवन्तं पवनपुराधीश शमय सकलगदान्।